अथातो यन्त्रविधिमध्यायं व्याख्यास्यामः इति सस्मादुरात्रेयादयो महर्षयः नानाविधानां शल्यानां नानादेशप्रबाधिनाम् आहर्तुमभ्युपायो यस्तद्यन्त्रं यच्च दर्शने अर्षोभगन्धरादीनां शस्त्रक्षाराग्नियोजने शेषाङ्गपरिरक्षायां तथा बस्त्यादिकर्मणि घटिकालाभुशृङ्गं च जाम्बवौष्ठादिकानि च अनेकरूपकार्याणि यन्त्राणि विविधान्यतः विकल्प्य कल्पयेद्बुद्ध्या यथा स्थूलं तु वक्ष्यते तुल्यानि कङ्कसिंहर्क्षकाकादिं मृगपक्षिणाम् मुखैर्मुखानि यन्त्राणां कुर्यात्तत्संज्ञकानि च अष्टादशाङ्गुलायामान्यायसानि च भूरिशः मसूराकारपर्यन्तैः कण्ठे बद्धानि कीलकैः विद्यात्स्वस्तिकयन्त्राणि मूलेऽङ्कुशनतानि च तैर्दृढैरस्थिसंलग्नशल्याहरणमिष्यते कीलबद्धविमुक्ताग्रौ सन्दंशौ षोडशाङ्गुलौ त्वक्षिरास्नायुपिशितलग्नशल्यापकर्षणौ षडङ्गुलोऽन्यो हरणे सूक्ष्मशल्योपपक्ष्मणाम् मुचुण्डी सूक्ष्मदन्तर्जुर्मूले रुचकभूषणा गम्भीरव्रणमांसानामर्मणः शेषितस्य च द्वे द्वादशाङ्गुले मत्स्यतालवद्वेकलालके तालयन्त्रे स्मृते कर्णनाडीशल्यापहारिणी नाडीयन्त्राणि सुषिराण्येकानेकमुखानि च स्रोतोगतानां शल्यानामामयानां च दर्शने क्रियाणां सुकरत्वाय कुर्यादाचूषणाय च तद्विस्तारपरिणाह दैर्घ्यं स्रोतोऽनुरोधतः दशाङ्गुलार्धनाहान्तः कण्ठशल्यावलोकिनी नाडीपञ्चमुखच्छिद्रा चतुष्कर्णस्य सङ्ग्रहे वारञ्च्यद्विकर्णस्य त्रिच्छिद्रा तत्प्रमाणतः वारङ्गकर्णसंस्थानानाह दैर्घ्यानुरोधतः नाडीरेवं विधाश्चान्या द्रष्टुं शल्यानि कारयेत् पद्मकर्णिकया मूर्ध्नि सदृशी द्वादशाङ्गुला चतुर्थसुषिरा नाडी शल्यनिर्घातिनी मता अर्शसाङ्गोस्तनाकारं यन्त्रकं चतुरङ्गुलम् नाहे पञ्चाङ्गुलं पुंसां प्रमदानां षडङ्गुलम् द्विच्छिद्रं दर्शने व्याधेरेकच्छिद्रं तु कर्मणि मध्येस्य त्र्यङ्गुलं छिद्रमङ्गुष्ठोदरविस्तृतम् अर्धाङ्गुलोच्छितोद्धृत्तकर्णिकं च तदूर्ध्वतः शम्याख्यं तादृगच्छिद्रं यन्त्रमर्षः प्रपीडनम् सर्वथापनयेदोष्ठं छिद्रादूर्ध्वं भगन्धरे घ्राणार्बुदार्शसामेकच्छिद्रा नाड्यङ्गुलद्वया प्रदेशिनी परीणाः स्याद्भगन्धरयन्त्रवत् अङ्गुलित्राणकन्दान्तं वर्क्षं वा चतुरङ्गुलम् द्विच्छिद्रङ्गोस्तनाकारं तद्वक्त्रविवृतौ सुखम् योनिव्रणे क्षणं मध्ये सुषिरं षोडशाङ्गुलम् मुद्राबद्धं चतुर्भित्तमम्भोजमुकुलाननम् चतुःशलाकमाक्रान्तं मूले तद्विकसेन्मुखे यन्त्रे नाडीव्रणाभ्यङ्गक्षालनाय षडङ्गुले बस्तियन्त्राकृतिमूले मुखेऽङ्गुष्ठकलायखे अग्रतो कर्णिके मूले निबद्धं मृदुचर्मणि द्विदारा नलिका पिच्छनलिकावोदकोदरे धूमबस्त्यादियन्त्राणि निर्दिष्टानि यथायथम् त्यङ्गु भवेच्छृङ्गं चूषणेष्टादशाङ्गुलम् अग्रे सिद्धार्थकच्छिद्रं सुनद्धं चूचुकाकृति स्याद्वादशाङ्गुलोलाबुर्नाहे त्वष्टादशाङ्गुलः चतुस्त्र्यङ्गुलवृत्तास्योदीप्तोऽन्तःश्लेष्मरक्तहृत् तद्वद्घटीहिता गुल्मविलयोन्नमने च सा शलाकाख्यानि यन्त्राणि नानाकर्माकृतीनि च यथा योगप्रमाणानि तेषामेषणकर्मणि उभे गण्डूपदमुखे स्रोतोभ्यः शल्यहारिणी मसूरदलवक्त्रे द्वे स्यातामष्टनवाङ्गुले शङ्कवः षट् उभौ तेषां षोडशद्वादशाङ्गुलौ व्यूहने हि फाणावक्त्रौ द्वौ दशद्वादशाङ्गुलौ चालने शरपुङ्खास्यौ आहार्ये बडिशाकृति नतोऽग्रे शङ्कुना तुल्यो गर्भशङ्कुरिति स्मृतः
आष्टाङ्गुलायतस्तेन मूढगर्भं हरे स्त्रियाः अश्मर्याहरणं सर्पफाणावद्वक्त्रमग्रतः शरपुङ्खमुखं दन्तपातनं चतुरङ्गुलम् कार्पासविहितोष्णीषाशलाकाः षट्प्रमार्जने पायावासन्नदूरार्थे द्वे दश द्वादशाङ्गुले द्वे षट्सप्ताङ्गुले घ्राणे द्वे कर्णेष्टनवाङ्गुले कर्णशोधनमश्वत्थपत्रप्रान्तं स्रुवाननम् शलाकाजाम्बौष्ठानां क्षारेग्नौ च पृथक्त्रयम् युञ्जास्थूलाणुदीर्घाणं शलाकामन्त्रवर्ध्मनि मध्योर्ध्ववृत्तदण्डा च मूले चार्धेन्दुसन्निभाम् कोलास्थिदलतुल्यास्या नासार्षोर्बुददाहकृत् अष्टाङ्गुला निम्नमुखास्तिस्रः क्षारौषधक्रमे कनीनी मध्यमाना मीनखमानसमैर्मुखैः स्वं स्वमुक्तानि यन्त्राणि मेढ्रशुद्ध्यञ्जनादिषु अनुयन्त्राण्ययस्कान्तरज्जुवस्त्राश्ममुद्गराः वध्रान्त्रजिह्वाबालाश्च शाखानखमुखद्विजाः कालः पाकः करः पादो भयं हर्षश्च तत्क्रियाः उपायवित्प्रविभजेदालोच्य निपुणं धिया निर्घातनोन्मथनपूरणमार्गशुद्धिसंव्यूहनाहरणबन्धनपीडनानि आचूषणोन्नमननामनचालभङ्गव्यावर्तनर्जुकरणानि च यन्त्रकर्म विवर्तते साध्ववगाहते च ग्राह्यं गृहीत्वोद्धरते च यस्मात् यन्त्रेष्वतः कङ्कमुखं प्रधानं स्थानेषु सर्वेष्वधिकारी यच्च इति श्रीवैद्यपतिसिंहगुप्तसूनुः श्रीमद्वाग्भटविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने यन्त्रविधिर्नाम 25तमोऽध्यायः।